राम राम सर्वेभ्यः स्वागतम वेलकम टू क्लास 14 ऑफ भागवत भाव गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. We will directly go to the new verses for today. Soumya, you can repeat verse number 70. Yasmat priya priya viyoga sayoga janma shokagnina sakalayonishu dahyamanaha dukkaushadham tadapi dukkham atadhiyaham bhuman bhramami vadame tava dasya yogam yasmat priya viyoga sayoga janma shokagnina sakalayonishu dahyamanaha dukkaushadham tadapi dukkham atadhiyaham bhuman bhramami vadame tava dasya yogam yasmat priya viyoga sayoga janma shokagnina sakalayonishu dahyamanaha
यस्मात् प्रिया प्रियवियोगसयोगजन्मशोकाग्निना सकलयोनिषु दह्यमानः यस्मात् प्रिया प्रियवियोग सयोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः यस्मात् प्रिया प्रियवियोग सयोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहम् दुःखौषधं तदपि दुःखमतद्धियाहम् दुःखौषधं तदपि दुःखमतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम् भूमन् भ्रमामि वद मे तव दास्य योगम् भूमन् भ्रमामि वद मे तव दास्य योगम् All of us. यस्मात् प्रिया प्रियवियोग जन्मशोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम् Next verse, Arjun. सोऽहं प्रियस्य सोऽहं प्रियस्य सोऽहं प्रियस्य सुहृदः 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 परदेवतायाः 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 लीलाकथाः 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 तव नृसिंह तव नृसिंह तव नृसिंह विरिञ्च गीताः विरिञ्च गीताः विरिञ्च गीताः अञ्जस्तितर्मी अञ्जस्तितर्मि अञ्जस्तितर्मि अनुगृणन् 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 गुणविप्रमुक्तः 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 दुर्गाणि ते दुर्गाणि ते दुर्गाणि ते पदयुगालय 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 हंससङ्गः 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 सोऽहं प्रियस्य सोऽहं प्रियस्य सोऽहं प्रियस्य सुहृदः परदेवतायाः सुहृदः परदेवतायाः सुहृदः परदेवतायाः लीलाकथास्तव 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 नृसिंह विरिञ्च गीताः नृसिंहविरिञ्च गीताः नृसिंहविरिञ्च गीताः अञ्जस्तितर्म्यनुगृणन् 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 अनुगृणन् the first na is tana only so Oh. anjastitarmyanugrृणन् अञ्जस्तितर्म्यनुगृणन् अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तः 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 दुर्गाणि ते दुर्गाणि ते दुर्गाणि ते
पदयुगालय हंससङ्गः पदयुगालय हंससङ्गः पदयुगालय हंससङ्गः सोऽहं प्रियस्य सुहृदः परदेवतायाः सोऽहं प्रियस्य सुहृदः परदेवतायाः सोऽहं प्रियस्य सुहृदः परदेवतायाः लीलाकथास्तव नृसिंह विरिञ्च गीताः लीलाकथास्तव नृसिंहविरिञ्च गीताः लीलाकथास्तव नृसिंहविरिञ्च गीताः अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तः अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तः अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय हंससङ्गः Whole verse. सोऽहं प्रियस्य सुहृदः परदेवतायाः लीलाकथास्तव नृसिंहविरिञ्च गीताः अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः. Good. So in the first and third line, we have been doing this. There is a visarga at the end. For example, Paradevatayaha, there is a visarga. Similarly, Guna Vipramuktaha, there is a visarga. We have in the script is also correct because the Sandhi has been performed there. Along with Sandhi, the script is there. That is how the traditional method of writing is. So you can, if you are able to read as सोऽहं प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंहविरिञ्च गीताः, then you can skip the visarga there. But during recitation, I will teach it along with Sandhi Vichcheda there. I will split the Sandhi and teach so that it is easier to recite. And for those who are memorizing or doing Parayanam, it is easier. So in your own scripts, you can put a bracket there and put a visarga. That means if you stop there, you have to give that visarga. Similarly, Vipramuktaha, that O will not come if you are stopping there. So you can put a bracket there and put a visarga for your own understanding. The script will not be changed. The script will be like this only. I hope it is understood. Next we will move on to Shloka 19. Soumya Bhagini. बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदम् उदन्वति मज्जतोनौः तप्तस्य तत्प्रतिविधिः य इहाञ्जसेष्टः तावद्विभो तनुभृताम् त्वदुपेक्षितानां
त्वदुपेक्षितानां त्वदुपेक्षितानां बालस्य नेह शरणम् बालस्य नेह शरणं बालस्य नेह शरणं पितरौ नृसिंह पितरौ नृसिंह पितरौ नृसिंह नार्तस्य चागदम् नार्तस्य चागदम् नार्तस्य चागदम् उदन्वति मज्जतो नौः उदन्वति मज्जतो नौः उदन्वति मज्जतो नौः तप्तस्य तत्प्रतिविधिः तप्तस्य तत्प्रतिविधिः तप्तस्य तत्प्रतिविधिः य इहाञ्जसेष्टः य इहाञ्जसेष्टः य इहाञ्जसेष्टः तावद्विभोतनुभृताम् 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 त्वदुपेक्षितानाम् त्वदुपेक्षितानां त्वदुपेक्षितानाम् बालस्य नेह शरणं पितरौ नृसिंह बालस्य नेह शरणं पितरौ नृसिंह बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नौः नार्तस्य चागदमुदन्वति मज्जतो नौः नार्तस्य चागदमुदन्वति मज्जतो नौः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः तावद्विभोतनुभृतां त्वदुपेक्षितानाम् तावद्विभोतनुभृतां त्वदुपेक्षितानां तावद्विभोतनुभृतां त्वदुपेक्षितानाम् बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नौः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः तावद्विभोतनुभृतां त्वदुपेक्षितानाम् नेक्स्ट वर्स संहिता यस्मिन् यतो यस्मिन् यतः यस्मिन् यतः यस्मिन् यतः यर्हि येन च यर्हि येन च यर्हि येन च यस्मिन् यतः यस्मिन् यतः यस्मिन् यतः यर्हि येन च यर्हि येन च यर्हि येन च यस्य यस्मात् यस्य यस्मात् यस्य यस्मात् यस्मै यथा यस्मै यथा यस्मै यथा यदुत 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 यस्त्वपरः परो वा यस्त्वपरः परो वा यस्त्वपरः परो वा भावः करोति भावः करोति भावः करोति विकरोति
विकरोति विकरोति पृथक् स्वभावः पृथक् स्वभावः पृथक् स्वभावः संचोदितः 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 तदखिलं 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 भवतः स्वरूपम् भवतः स्वरूपं भवतः स्वरूपं यस्मिन् यतो यर्हि यस्मिन् यतो यर्हि यस्मिन् यतो यर्हि येन च यस्य यस्मात् येन च यस्य यस्मात् येन च यस्य यस्मात् यस्मै यथा यस्मै यथा यस्मै यथा यदुत यस्त्वपरः परो वा यस्त्वपरः परो वा यस्त्वपरः परो वा भावः करोति भावः करोति भावः करोति विकरोति पृथक् स्वभावः विकरोति पृथक् स्वभावः विकरोति पृथक् स्वभावः संचोदितस्तदखिलम् संचोदितश्च संचोदितस्तदखिलं संचोदितस्तदखिलं भवतः स्वरूपम् भवतः स्वरूपं भवतः स्वरूपं यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुत यस्त्वपरः परो वा यस्मै यथा यदुत यस्त्वपरः परो वा यस्मै यथा यदुत यस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः भावः करोति विकरोति पृथक् स्वभावः भावः करोति विकरोति पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपम् संचोदितस्तदखिलं भवतः स्वरूपं संचोदितस्तदखिलं भवतः स्वरूपम् यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुत यस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपम् Now I will recite these 4 verses for revision check and then we will move on. यस्मात् प्रिया प्रियवियोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम् सोऽहं प्रियस्य सुहृदः परदेवतायाः लीलाकथास्तव नृसिंहविरिञ्च गीताः अञ्जस्तितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः बालस्य नेह शरणं पितरो नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नौः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टः
तावद्विभोतनुभृतान् त्वदुपेक्षितानां यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुत यस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितस्तदखिलं भवतः स्वरूपम्. नमः सर्वेभ्यः. थैंक यू. वी विल मीट अगेन नेक्स्ट वीक शनिवासरे पुनर्मिलामः. नमो नमः सर्वेभ्यः.